ओम नमो भगवते वासुदेवाय श्री वासुदेवाय श्री कृष्णचंद्र परमात्मने नमः। श्रीमद्भागवते महापुराणे पंचमस्कन्धे पंचविंशोऽध्याय श्रीशुकुवाच तस्य मूलदेशे निरुद्य जनसहस्रान्तरास्ते यावे कलां भगवस्तामसि जातमाख्यायन्त इति सात्वरीत्या द्रष्टुदस्यदो शङ्करशरमहामित्युभिमानलक्षणं जं शङ्करशरमित्याचक्षते यस्येदं कृतिमण्डलं भगवतो अनन्तमूर्ते सहस्रशीर्ष एकस्मिन्नेव शीर्षा निगृह्यमाणं सिद्धार्थ इव लक्ष्यते यस्य वायदं कालेनोपनपसं गृहीरशतः अस्येदं कृतिमण्डलं भगवतो अनन्तमूर्ते सहस्रशीर्ष एकस्मिन्नेव शीर्षा निगृह्यमाणं सिद्धार्थ इव लक्ष्यते यस्य वायदं कालेनोपशमनं धीरसतो वर्षविरतितरुचिरभ्रमद भुवन्तरेण सङ्कर्षणो नाम्न रुद्र एकादशव्यूहसहस्रक्षितिसङ्ख्यं शूलमत्युलम्बदुष्टिस्थं यस्याङ्घ्रिकमलयुगलान्तरुणविसर्जनं पखण्डी मङ्गलमण्डलवेश्वपतया सह सात्वे भैरकान्तभक्तियोगिनानवन्तः स्ववदानि परिस्फुरकुण्डलप्रभामण्डलगण्डस्थलान्ते मनोहराणि प्रमुदितमनसा खलु विलोकयन्ति यस्यैव हि नागराजकुमारी आशिषासानसानाश्चर्यमङ्गलं विलसितविगविशदविपुलध्वलसुभगरुचिरभुज रथस्तमदम्भेष्वगुरुचन्दनकुङ्कुमपङ्कानुलेपनावलिलाम्बमानिधिर्मनसोन्मन्थिहृदयः मकरध्वजा केशरुचिरललिता स्मितावलतुलितागमद मुदितमवधूधिततारुणकरुणालोकनयनः वदनारविन्दं सविडं किल विलोकयन्ति स एव भगवन्तो नन्दगुणार्णव महादेव उपसंहर्ता हर्षरोषवेगो लोकानां स्वस्तया अस्ति ध्यायमाना सुरारोरगविसिद्धासितगन्धर्वविद्याधरमुनिगणैः नवमुदित विकृतविफललोचना सुललितमुखरिकामृतमाप्यायमाना स्वपार्षद विबुधयूथ परिम्प्लावनाग्रमुदितविकामोदपाद्भर्षणेव माध्यमधुकर प्रतान् मधुरगीतश्रियमेदयन्तीं स्वामनमालां विलवासा एककुण्डलो अलकुकरकृत सुभग सुन्दरसुरो भगवान् माहेन्द्र वारुणेन्द्र इव काञ्चने कक्षामुदारिलो बिभर्ति मनुश्रुतो ध्यायमानो मोक्षमानो मनादिकालकर्मवासनाकृतिमविद्यामयं हृदयग्रन्थि सत्वरजस्तमोयमन्तर्हृदयं गतः सुनिर्भिदनित्यस्याहुभावान् भगवान् स्वयंभुवो नारदसतुदुम्बुरा सभायां ब्रह्मणा संश्लोकमयामास उपस्थितिलयहेतवोऽस्य कल्पा सत्त्वाद्यप्रकृतिगुणयदीक्षया सन् यद्रूपं ध्रुवमकृतं यदेकरमात्मं नानाविधकतसु वेद तस्य वर्त्मा मूर्तिन पुरुषकृपया बभार सत्वं संशोधं सदसदिदं भवाति यत्र यल्लीला मृगपतिरदतो न वद्या मातुं स्वजनां निमिताधारवीर्य यन्नाम श्रुतमनुकीर्तयकेन कस्मादार्तो वा यदि पतितप्रबलाम्बुदाद्वा हल्यन्त्यहं सपति मृणमनेषु मन्द्यं कंसेशा भगवतः प्रियन्तमुक्षुः मूर्धन्यप्रीतमनुवत्सहस्रं मूर्धो भूगोलं सरसिजरे समुद्रसत्त्वम् आनन्दजातमितविक्रमस्य पुम्ना कोवीर्यानधिकते सहस्रदिग्वः एवं प्रभावो भगवानन्तो दुरन्धविद्यो गुणानुभावः मूले रसाया सिद्धात्मतन्त्रो यो लीलजास्मां कृतिजते विभर्ति एताजेवेव नृपतिरुपगतव्यापतयो यथा कर्म विनिर्मिता यतोपदेशमनुवर्तिता कामान् कामये कामयमाने एतावरहि राजन्पमुष प्रकृतिलक्षणस्य धर्मस्य विपाकितस्य उच्चवच्चा विश्वदृशा प्रयस्था प्रश्नं व्याचक्षतेकमन्यकथायाम् इति श्रीमद्भागवते महापुराणे पारमहंसामृतायां प्रथमस्कन्धे भूविवरविद्युपरवर्णं नाम पञ्चविंशोऽध्यायः षष्ठीविंशोः राजोवाच महर्षे तद्वैचित्रं लोकस्य कथमति ऋषिरुवाच द्विगुणात्मकर्तुः श्रद्धया कर्मकतया पृथग्विधा सर्वा एष सर्वस्य तारतम्येन भवन्ति यथेदानीं प्रतिसिद्धलक्षणस्य धर्मस्य तिष्ठकर्तुः वेशादृश्यात्मकर्मफलं विशुद्रोषं भवति या नद्य विद्या कृतमकामानां परिलक्ष्मणा कृते सहस्रप्रवृत्त्या तासां प्राचुर्यानुवर्णयिष्यामः
राजोवाच नरकानां भगवन् किं देशविषया स्व बहिश्रीलोक्याहो दिशु नराल इति ऋषिरुवाचः अन्तराल एव त्रिजगत्यासु दिशि दक्षिणस्यामधूतामुद्भिर्विष्टाश्च जलाद्यस्य अग्निश्वादादयः पितृगणः इति स्वानां गोत्राणां परमेण स्वाधिना तस्य एवाशीष आशासाने निवसन्ति यत्र हवा भगवान् पितृराजो वेदस्वतः स्वविषयं प्राप्ति येषु स्वपुरुषैर्धन्तु सुसंपन्तरे संवरेतेषु यथार्कं कर्माद्वद्यं दोषमिवानुकूलं भगवच्छासनः स गणोदमं धारयति तत्र एके नरकानेकाविंशति गायन्ति अथ तांश्चे राज्यन्यां रूपलक्षणतो नौ पुनरुत्कृष्यमानमातामिस्त्रन्ददामिस्त्रो रौरव महारौरव कुम्भिपाक कालसूत्र समिपत्रवनं शूकरमूखमन्दकूपः कृमिभोजन सन्दं सन्तप्तं शूर्मिव्रतकण्टकः साल्मलिवैतरणी पुजोदप्राणरोधो विषमनं लालावक्षः शारमेयाजनवावीचि ईरयः पानमिति किञ्चक्षारकर्दमो रक्षागणभोजन सुलप्रेतो दन्तसूकुरो वीटनिरोधनः पर्यावर्तनः सूचिमुखामित्यष्टाविंशतिनरकाः विधिवत् यातना भूमयः तत्र यस्तु परवित्तापत्य कलत्राण्यपरहन्ति स हि कालपाशपदो यमपुरुषैरतिभयानैकतामिस्त्रे नरके बलानिपात्यते असनानुतपरार्पानदण्डाताडन संस्तर्जार्दनादिभिः निर्यातनाभिर्यात्यमानो जन्तुर्यत्र कल्मषमापदिशन्ति एकैकं पुरुषामुपादयते तामिस्त्रप्रायैः एवमेव अन्धतामिस्त्रेयस्तु वाञ्छयित्वा पुरुषं दारादिनुपर्युक्ते यत्र शरीरे निपात्यमानो यातनास्तु वेदनया नष्टमतिर्नष्टदृष्टिश्च भवति यथा वनस्पतिर्वृत्तयमानमूलतम तस्मादन्धतामिस्त्रमुपदिश्यन्ते यस्वीयः वायतनमिति मभेदमिति भूतद्रोहेण केवलं स्वकुटुम्बमेवादनुपदिनं प्रयुष्यानि स तद्विहाय स्वयमेव तदुभयनरौरभे निपतति एद्भिः यथैवानुमना विहंसीताधन्तव परत्र यमयातना भुगतं त एव रुर्वे भूत्वा यथा त्वमेव विहिषन्ति तस्मादुर्वमित्याहुरुमिति सर्पादति क्रूरसत्त्वापदेशः एवमेव महारौरो यत्र निपतितं पुरुषं द्रव्यादानामरुरवक्तं द्रव्येन धारयन्ति य केवलं देहरम्भः तस्वीवः उग्रपशुनपक्षिणो वा प्राणतः उपरन्दयति तमकपकरुणं पारुषदैरपि विग्रहति मत्रुपुत्रं यमानुचरा कुम्भिपाके तप्ततेले उपरन्धयन्ति यस्वीवः पितृविप्रब्रह्मदृक्ष कालसूत्रधङ्नके नरके अयुतभुज योजनपरिपण्डले ताम्रपये तत्तखले उपर्यदस्ताद्यन्दरका भामयति तप्यमाने भिनिवेशते क्षुत्पिपासाभ्यां स दह्यमानान्तर्बहिः शरीर आस्ते शेते न तिष्ठते वा तिष्ठति परिधावति यावन्ति परो पशुरूमानि तद्वसहस्राणि यस्वीह वै निजवेदपात्पथादनापद्यक ततः पाखण्डं चोपगतस्ता तमसि पत्रवनं प्रविश्य कषया प्रहरन्ति तत्र हासविव ततो धावमाना उभयो दारेस्तालवनादिपत्रे निच्छिद्यमाना सर्वाङ्गुजाह्योमिति स्मृति परमया वेदया चित्तदा पदे पदे निपतिते स्वधर्मः पाखण्डानुगतं फलं भुङ्क्ते यस्वीव वै राजा राजपुरुषो वा अण्डन्ये दण्डं प्रणयति ब्राह्मणे वा शरीरदण्डं स पापीया नरके मूत्रशूकरमुखे निपतति तत्राति बले निविश्यमाना वयवयोः यथेवेन क्षुददण्डास्तार्तर्क्ष्वरेण स्वरयन् कच्चिन् मूर्छितः कल्मलमुपगतो यथेवाप्तदृष्टिजानुक्रुद्धः अस्वीवः वै भूतानामीश्वरे उपकल्पितवृत्तीनां मविविक्तरपरविथानां स्वयं पुरुषो कल्पितवृत्ति निर्विक्तपथ्यवथो व्यथा मातरति स परत्रान्धकूपे तदपि द्रोहेण निपतिति तत्र हासौतेर्जन्तुभिर्मृगा पशुमृगपक्षी शरीरसूपेर्मयकसूके कामकुत्वा मक्षिकादिभिर्जैके आद्भिर्दुग्धपाते स्मृतोभिरुह्यमानः तमसि विहतनिद्रानिवृत्तिरब्धमानवस्था न परिक्रामयति यथा कुशरीरे जीवः यस्मिवाः सविभ्राज्यास्यान्ति यत्किञ्चन नोपतन
मंदिर निपत पंचजगनो वायसंस्तुतः सपरत्र कृमि भोजने नरकाधमे निपतित तत्र सहस्र सहस्र योजने कृमि कुंडे कृमि भूत स्वयं कृमि भेनेव भक्ष्यमान कृमि भोजनो यावद्यत प्रेत प्रपात बाहुधातु निर्वेश्यमात्मानं यात यते यस्वी वेस्तेन गलद्वा हिरण्यस्रत्नादीनि ब्रह्मणस्य वाह वा परन्त्यस्य वाना परिपुरुषतममूत्रराधन यमपुरुषाय वमेश्वरिग्निपिण्डे स्वदंसे स्वचि निष्कृषयन्ति यत्प्रियभागं यां श्रियगमज्ञं वा पुरुषं योषिद्विधिगच्छन्ति तावमूत्रकज्या ताडन्त्यामिस्त्रमया कूर्मलोहमज्या पुरुषमालिङ्गयन्ति श्रियं च पुरुषरूपया सूर्म्या अस्मिववे स्वर्गाभिगमस्तमं मूत्र निर्यव्रतमानं मृतकण्टकसालमलीग्वरामुप्य निष्कर्षयन्ति येत्प्रियवे राजन्या राजपुरुषा वा पाखण्डा धर्मसेतुं भिदयन्ति ते सम्परत्य वेतरण्या निपतन्ति भिन्नमर्यादास्तस्यां नीरयपरिखा भूतानां नद्यां यागो गणेशि ततो भक्ष्यमानात्मनः आत्मनः न विद्युयमानाश्चाशुभिर्भुज्यमानाः स्वाग्नेन कर्मपाकमनुस्वरन्तु मुद्रापूजरोणितकेशननखास्तिमिर्वेदो भांसवसा वाहिन्या उपतयन्ते एप्रियवे मृगशीलो मृगवृषलीपतयो नष्टशौचाचारग्निवानस्वतत्यजलया पशुचर्या तरन्ति ये चाभिप्रेत्य विमूत्रश्लेषामृतपूर्णं तरन्ति तेषां विपस्सुमस्रन्ति ये त्रिभवे स्वगर्धपपतयो ब्रह्मादयो मृगविहाराः तीर्थे च मृगान् घ्नियन्ति तान् सम्परन्तान् लोकलक्ष्यभूतानां पुरुषा इत्युभिर्विद्यन्त्यन्ते यत्प्रियविदम्बिकादम्बजगनेषु पशून् विषयन्ति तामुस्मिन् लोके वेशे नरके पतिता निरते पतयो यातयित्वा विशसन्ति यस्मिवेश्वरणां भार्यां विजोरेत पातयन्ति कामोहितस्तुभां पापकृतमुत्ररेतरेतकुल्ल्यां पातयित्वा रेतः सम्पादयन्ति ये त्विहवे दस्वयोग्निनागरदा ग्रामान् सातर्वान् विलोम्पति राजानं राजभटावात्वा तश्चाम्पि हिरिपते अमद्युताव्रतद्रष्टास्वान् सुतप्तसतानि विशन्तिश्च सर्वसं खादयन्ति अस्त्वीव वानुत्रं वदति साक्षी द्रव्य विनिमये दाने वा कथञ्चिन् वै प्रेत्य नरकेषु वितपत्य शीरां निरवकाशयोजन सतोदरात्रयगिरिमृद्धा सम्पादयति यत्र जलमिव स्थलमस्पृष्टमवभासते तदवीचिमत्तिलसो विशीर्यमान शरीरो न मीर्यमाने पुनरारोपी पुनप्रवृत्ति यस्मिन् वे प्रियो राजन्यो वैश्यो वा सोमपि तत्कलत्रं वा शूरां प्रत्यस्तोऽपि वा पिबति प्रमादता तेषां वीर्यं नीतानुपरसि पदाक्राम्यस्य वह्निना द्रवमाणां कार्श्यस्य निशसन्ति निसञ्चन्ति अथ च स्वीव वा आत्मनसंभावेन स्वयमावधवो जन्मतवो विद्याचार वर्णाश्रमवतो वर्यसो न बहुमन्येत स मृतक एव मृत्वाक्षारकर्दमे निरेवाक्षिरा निपातितो रुरन्त्यायातना जश्नोदे यत्विवे पुरुषा पुरुषमेधेन दण्डयति याच्च श्रियो नृपवसुन् खादयन्ति तं च ते बसव इव निहते यमसदने यातयन्तो रक्षो गणासे निशौनिका इव स्वधीननादावस्कृक् पिबन्ति नृत्यति गायन्ति च रुच्यमाणयते पुरुषादाः एत्विहवागनागसंज्ञे ग्रामे वा वैश्वब्रह्मकेरुपसुतानुविश्रम्यजीविषूनवशूलपुसूत्रादिषु प्रबोधान् क्रीडेन कतया यापयन्ति तीर्थप्रेता यमयातनासु शूलादिषु प्रोतात्मानाक्तृभ्यां चाभिद्यतः कङ्कवटादिभिस्तते तस्मिन् विद्युते तुण्डे रहन्त्यमाना आत्मसफलं स्मरन्ति एत्तिहवे भूतानुदेव्यन्ति नराहुल्भवान् स्वभावा यथा दन्तसुकरातेऽपि प्रेते नरके नन्दसुकराख्येन दीपयन्ति तत्र न दन्तशूकाः पञ्चमुखाः सप्तमुखाः उपसृज्य रसन्ति वा विलेशवान् तीयेस्त्विहवान्धवटाकुशलागुहादिषु भूतादिरुद्यन्ति तथा मुत्र देवी सूनपवेश्य सकरेण वह्निना धूमेन निरुदयन्ति यस्त्विहवाम् अतिनिरभ्यागतान् वा गृहपति सकृदुपगतमन्युर्
दिदक्षुरीव पापेन चक्षुषा निरक्षते तस्य चापि हृदये पापदृष्टिरक्षिणे वक्रतुण्डो वृधाः कङ्काकाटङ्काकवटादयः प्रसज्यरूदान् प्रजोर्बलादुपरिवाटयन्ति यस्वीव वाढ्याभिमतिं झङ्कृतिर्किश्च प्रेक्षणा सर्वतोभिर्विशङ्के अर्थव्यसनानासचिन्तया परिशुष्यमान हृदयबन्धु निवृत्तिमन्वगतो ग्रह इवार्थमभिरक्षति स चापि प्रेत्य तदुपादनो तत्संरक्षणं समलं ग्रहः शुचिमुखो नरकेऽधिपतित यत्र हवावित्तग्रहं पापपुरुषं धर्मराजपुरुषावायका इव सर्वतोऽङ्गेषु परिवारयन्ति एवं विधा नरको यमालये सन्ति शतशः सहस्रस्तेषु सर्वेषु च सर्वः एवा धर्म वितरणो ये केचित् विदोदितानुदिता सावयन्ति निपते परिहारेण विशन्ति तथैव धर्मानुवर्तिन इत्यत्र इह तु पुनर्भवेत् उभयशेषाभ्यां विषयन्ति निवृत्तिलक्षणमार्गः आवादेव ख्याता एवादिविकण्डूकसु चतुर्दशधा पुराणेषु विकल्पित उपगीयजत्यत् भगवतो नारायणस्य साक्षात् महापुरुषस्य सविष्टम् रूपमात्मा माया गुण मय वर्तुनिराभ्यां मादता पठिनी श्रोणि श्रावयन्ति स उपगेयं भगवता परमात्मनो ग्राह्यमपि श्रद्धा भक्ति विशुद्ध बुद्धिर्वेदाः श्रुत्वा शूलं तथा सूक्ष्मं रूपं भगवतो जने शूले निध्यात्मात्मानं सहि सूक्ष्मं ध्रिया निवेदयेदिति भूदीपवर्ष सरसिद्रिननपः समुद्र पातालदिं नरकभागललोकसंस्था गीतामया तव नृपात् बुधमीश्वरस्य शूलं वपुषकलजीवनवि जीवनिकाय धर्मधामः श्रीमद्भागवते महापुराणे वैयासिक्यामष्टां दस्यां सहस्रसारसहस्रां परमहंस्यां संहितायां नृकारुवर्णं नाम भद्रविंशोऽध्यायः कृष्णार्पणमस्तु ओं तत्सत् ओम नमो भगवते वासुदेवाय श्रीमद्भागवत महापुराणं षष्ठस्कन्ध प्रथमः राजोवाच निवृत्तिमार्गकृत्वादो भगवता पुरा ब्रह्मयोगोपलब्धेन ब्रह्मणा संनुदारति प्रवृत्तिलक्षणात् भद्रे गुण्या विषयो मन योगसाधि प्रवृत्तिर्गुणः सर्ग पुनः पुनः अधर्मलक्षणानां नारकाचुरनुवर्तिना मनवन्तरित व्याख्याताय स्वयं भुवे यतः प्रियवृत्ता नपादोर्वंशकस्तरितानि च द्वीपवर्ष समुद्राजिन्युतिदानवदपुनस्मृतिं धारामण्डलसंस्थानं भागवं भगलक्षणमानतं ज्योतिषां विवराणां तयते समदृशद्बुभुः अधुनेव महाभागे देव नरकान्नरः नानायुगोयतिदान्योन्यतनमे व्याख्यामुमर्हति श्रीशुकाच यते देवावचितं यथा संहसकृतस्य कुर्यान्मुद्दिक्तिपाणिभिः ध्रुवं च सवै प्रेत्य नरकानुपैति ते कीर्तिदा देवकमस्तिग्मयातनः तस्मात् पुरेवास्पियुपापनिष्कृतो यतेव मृत्योपविद्यतात्मनः दोषस्य दृष्ट्वा गुरुतावघं यथा विशक्तिकृत्सेन सदा निदान्वेन् राजोवाच दृष्टोभ्यां यत् पापं जानेनात्मनो इदं करोति भूयो सप्रायति तमथो कथं कच्चिन्न निवर्तते भद्रा कथित सरति तत्पुनः प्रायश्चितं कोट्पाकं मध्ये कुञ्जरसौरसौचव्रतः श्रीशुकवाच कर्मणा कर्मणि रोचयान्ति को विशति तद्विद्यतविधाकार्यसदुत्पादितं विमर्शनं नाशपशवैनानां व्याधयोऽपि भवन्ति एवं यमकृतत्रान्धने सीमाय कल्पते तवथा ब्रह्मचर्येण समिने तदपेन च त्यागेन सतशोचाभ्यामिमेन नियमेन च देहवाग्बुद्धिहं धीरा धर्मज्ञा सद्यार्विदा क्षिप्रत्येकं नदतिवेनुकुलमविभानलः केचित् केशलया भक्त्या वासुदेव पराजना अर्घनुरन्तिकार्षेण यहाराभिभास्वर तथा न तथा यज्ञमनराजनपुजते तद्वादिति यथा कृष्णप्रीतिर्प्राणः सद्युपुरुष निवेशया सग्रेचीनो यमलोके बन्धाक्षेमो वृद्धोपया सुशीला जातवो यत्र नारायण पराजना प्रायश्चितानि तीर्थानि नारायण पराङ्मुखं नस्कृत्योनि राजेन्द्रसुखा सुराकुम्भ विभाग्रह सकृन्मना कृष्णपजारमिन्देव निर्वेशितं तद्गुणरागिरैर्यः न तेजमं पादपतत्सतटपटान् स्वप्नेऽपि पश्यन्ति तीर्णनिष्कृताः अत्र तोदरन्ति ममितिहासं पुरातनं भूतानां विष्णुमदितो संवादति निरोधपदकन्यागुप्ते कान्यागुप्ते द्विधा कच्चिदासी प्रतिरजा मिलनाम्ना नष्टतमाचारो दासः संविदूषितः वन्द्यगतयुगयोगे कहितामृतिमासितानि बृहत्य कुटुम्बासु चिरजातनं देहिनाम् एवं निवसतस्तस्य लालनं यासनतु सुदान काले जगदान महाराज पृष्ठान भगत तस्य प्रवरस्य पुत्र दशरथं योगमयः
बालो नारायणो नाम्ना पितृदोर्भृत्वान् सबद्धहृदयस्तं तस्मिन् नरभर्गे कलभासिन निरक्षमाणात्मलीलामुषपति रघुबुधा मञ्जमान विद्वान्खा जनबालक्ति निरानुदः बोधिनन् पापिहन् मूढो सर्वेदात् निलकन्तुकं स एवं वर्तमानग्नो मृत्युकालो उपस्थिते मतिप्रकारतनय बाले नारायण वहे सपादहस्तान्द्रेन्द्रष्ट्वा पुरुषान् वृतं भूषदारुणान् वक्रतुण्डार्बुदसौम्यं नात्मनं विद्वागतां दूरे किन्नकासक्तं पुत्रं नारायणाभयं प्लाप्लितेन स्वचारे राजुवर्गालोकेन्द्रियहरिशम्य प्रियमाणस्य अभूतो हरिकीर्तनम् भर्तृनाम महाराजा पार्थदास सहस्वान्ना विकर्षतो निनवृदियादासी पति मदान्यजामिलम् यमप्रेषान् विदुष्णुदूता वारयामुदुर्वृद्धिसाउचु निविशदार्तां स्थितमेश्वैवस्वता पुरासरा ये यूयं प्रतिद्वारो धर्मराज सशासनं कस्मायुतरायात कस्मात् निषेधता किमदेवावदेवा वाजितं किं सिद्धसत्तमः सर्वे पद्मफलाक्षाक्षापितकोशयवासदम् किरीटिनागुण्डलिनो लसत्पुष्करमालिना सर्वेण नूतपस्यासीनतारुभरुर्बुधा धनुरेशाङ्गदास संघचक्रामुदाश्रियादिशोभितमार्वितकुर्वन्तस्य नरोचिता किमर्थं धनपालः स किन्नारान्नो ऋषेदतः श्रीदुवाच इत्युक्ते यमदूतेस्थिर् वासुदेवयुक्तकारिणा तान् प्रत्युचु प्रतिषेधं मेघनिल्हादयार्गिरः विष्णुदूता ऊचुः यूयं मे धर्मराजस्य दिनिर्धिकारिणात् ब्रूतधर्मस्य नस्तस्त्वं धर्मस्य लक्षणं कथं विध्रियते दण्डः किं भवास्यस्थानमीप्सितं दाण्ड्या किं कर्णः सर्वे हवस्वीकचिन्नृणां यमदूतावाच वेदप्रणीतो धर्मो यधर्मस्था विवर्यः जेदो नारायण साक्षात् स्वयं पूरिति सुश्रुतः येन स्वामनिर्भावारजसत्त्वमुदादिदा गुणानुमकरिहारूपेण विभाज्यन्ते यथाद्यथम् सूर्यग्निखं रज्गाः सोमसन्ध्या अनिदिशः कंकुकालो धर्म इति दीयते देवस्य साक्षिणः एतेरधर्मविग्रहतः स्थानं दण्डस्य युञ्जते सर्वे कर्मानुरुद्धेन दण्डमहन्तिकारिणः सम्भवन्ति भद्राणि विपराते निधानककारिणां गुणसङ्गोश्चिति हवान् स यकर्मको दीनवान् सा धर्मो धर्मवेद समीपितं स एव तत्फलं भुङ्क्ते तथा तावदनुपुत्रवैधेह देवप्रवरास्ते विद्युत्मुपलक्ष्यते ते भूतेषु गुणवैचित्र्यः तथा यत्रानुपद्यते वर्तमानो इदं कालो गुणविघ्नाभङ्को विधा एवं जन्ममानिरेते यो रेतधर्माधर्म निदर्शनम् अनवश्य पुरदेवी च पूर्ववृत्तं विपस्थितम् अनुमीक्षां तदे पूर्वं मनसा भगवान् नजः यथाग्न तदमसा युक्तं प्रदाते वक्तव्येव च नावेद पूर्वमपरं धनश्च जन्मस्मृतिस्तुधा पंचमी गुरुतेश्वरधन पंचवेदा स्पंदपि एकस्तु षोडशेन त्रिस्वयं सप्तदो सप्तदशोष्णुते तदेत षोडशकलकलमेन्दं शक्तिधरयामहं दत्ते देवं शिर्वसकलसभयादितहं दह्याग्नोदितसुदृढगोचेतन कर्माणि कायदे कुकादरिवात्मानं कर्माच्छादमुच्यते न हि कच्चिदहमपि धातुं निश्चयन् गर्भकथं कायते कर्म गुणे स्वाभाविकैर्बृहत् व्यक्तं भवति यथाग्नो यथा बीजं तद्भावेन यथा एव प्रकृतिरङ्गेन पुरुषस्य विपर्यासि स एव नितरारासित सदङ्गनि पल्लवे एवं हि श्रुतसम्पन्नशिलवृत्त गुणालया धृतव्रतो मधुर्जान्तः सत्यवान् मन्त्रविच्छुचिः गुर्वन्द्यादिविरुद्धानं सुतजानिर्भयङ्कृता सर्वभूतधरात्माभिर्मार्गवान् हृदयकः एकादशो वनं जातः पितृसन्देशकृद्विधादाय तत्र आवृत्तफलपुष्पसमन् समित्कुशान् ददर्श कामिनां गच्छे शूद्रं स भुञ्जिधा वित्वा च मधुमेरयं महाधूर्णितनेत्रयाः वतया विशलानीं किरन्तमनुगायन्तं रसन्मन्यं धार्मिके दृष्ट्वा तं काललिप्तेन वायुना परिवारितं जगामा च वयसं ते सहस्रे मोहिताः स्तम्भयनात्मनमात्मानं यावत्सत्त्वं यथावृतं न सजाक समाधातुं मनोमनो विवेदितं तस्मिन् वित्तसरव्याज्य ग्रहग्रस्तो विचेतनतमेव सहजायन् स्वधर्म विजरामः तामेव ध्वजयामास पितृर्विनीतावत् ग्रामीणकामे प्रसिद्धेन यथा तथा विप्रां स्वभार्यमप्रोढां कुले महतिदं पितामिभस्य सर्जातिरापस्फुटां निवृत्तुतिः ततस्ततः सोमनिर्वधेनायतु नान्यतो धनं व्यवहारात् च कुटुम्बिन्नकुटुम्बं मन्दितभयं यदा सौ शास्त्रदुर्लङ्घ्य स्वैर्गुरहिति आवर्तनं चिरं कामं धुयासुरस्तुतिर्मलः तयेनं दण्डपाणि प्रकाशं विलवृषं निधारं मित्रदण्डेन सुधृतिः श्रीमद्भागवते महापुराणे पारमहंसां संहितायां कृष्णार्पणमस्तु।